विश्वमन्यन्निविशते यदे यजते विश्वापो विश्वाहोदेति सूर्यः न ते अदेवः प्रतिभो निवासते यदे दशेभिः पथरैरथर्यसि प्राचीनमन्यदनुवर्तते रज उदन्येन ज्योतिषायासि सूर्या येन सूर्यज्योतिषा बाधसे तमो जगच्छ विश्वमुदीर्षि भानुना तेनास्मद्विश्वामनिरामनाहुतिमपामि वाममदुष्वप्नियं सुवा विश्वस्य हि प्रेषितो रक्षसि प्रथमहेळयन्नुच्चरसि स्वधा अनु यदद्यत्वा सूर्यो पप्रवामहे तन्नो देवा अनुवंसेरतक्रतुम् तन्नो द्यावा पृथिवी तन्न आप इन्द्रः शृण्वन्तु मरुतो हवं वचः माशूने भूमसूर्यस्य सन्दृशे भद्रं जीवन्तो यरणामसीमहि विश्वात्वा सुमनसः सुजक्षसः प्रजावन्तो अनमेवा अनागसः उद्यन्तं त्वामित्रमहो निवे निवेज्योग्जीवाः प्रतिपश्येम सूर्या महित्योदर्भिभ्रदन्ता विजक्षणभास्वन्तं जिक्षुषे जिक्षुषे मयः आरोहन्तं बृहतः पाचसस्परिवयं देवाः परिपश्येम सूर्या यस्य ते विश्वा भवनानि केतुना प्रचेरते निज विशन्ते अक्तुभिः अनागास्त्वेन हरिकेश सूर्याह्नाह्नानो वस्य सावस्य सोदिः शन्नो भवजक्षसा शन्नो अह्नाशं भानुनाशं हिमाशं घृणेन यथाशमध्वञ्चमसद्दुरो नेरत्सूर्यत्र निरन्धेः चित्रम् अस्माकं देवा उभयाय जन्मने शर्म यच्छदद्विपदे चतुष्पदे अदत्विपदूर्जयमानमासि तन्तदस्मै संयोररपोदधातना यद्वो देवाश्च क्रमजिह्वया गुरुमनसो वा प्रियुते देवहेरणम् अरावायो नो अभिदुत्सु नायते तस्मिन् तदेनो वसवो निधेतना सूर्यो नो दिवस्पादो वादो अन्तरिक्षात् अग्निर्नः पार्थिवेभ्यः जोषा सवितर्यस्य देहरशतं सवाङ्गर्हति आहिनो दित्युतः पतन्त्याः चक्षुर्न देवः सविदा चक्षुर्न उत पर्वतः चक्षुर्धादानधातुनः चक्षुर्न देहि चक्षुषे चक्षुर्विख्यैतनोभ्यः सञ्चेदं विजपश्येम सुसन्दृशं द्वावयं प्रतिपश्येम सूर्या विपश्येम नृचक्षसः बिभ्राट् बृहत्पिबत सोम्यं मध्वा युर्दधत्यज्ञपदावविहृतम् वातजूतो यो अभिरक्षदित्मना प्रजाः पुपोष पुरुधा विराजति बिभ्राट् बृहत्सुभृतं वाजसानमन्धर्मन् दिवो धरुणे सत्यमर्पितम् अमित्रः वृत्रः दस्य हन्तमञ्ज्योतिर्जज्ञे असुरः सपत्नः इदं श्रेष्ठं ज्योतिषां ज्योतिरुत्तमं विश्वजिद्धनजिदुच्यते बृहतो विश्वभ्राट् भ्राजो महिसूर्यो दृश उर्वप्रथे अच्युतं बिभ्राजन् ज्योतिषा स्वा अरगच्छारो जनन् दिवः येनेमा विश्वा भुवनान्याभृता विश्वकर्मणा विश्वदेव्यावता आयङ्गोः पृष्णिरक्रमेण सदन्मातरं पुरः पितरं च प्रयन् स्वाहा अन्तश्चरतिरोचनास्य प्राणादपानति व्याख्यान्महिषो दिवम् त्रिंशद्धामविराजति वाक्पतङ्गाय धीयते प्रदिवस्तोरहद्युभिः अर्दञ्ज सत्यं चाभेत्था तपसोऽध्यजायत
ततो रात्र्यजाय ददतः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि निदधत् विश्वस्य विशतो वशी सूर्या चन्द्रमसो धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो स्वः सविता पश्चादात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः स्वतु सर्वतां सविता नो रासतां दीर्घमायुः षष्टिर्जोर्धर्च स एतासां सौर्याणाम् श्रीसूर्य एव देवता अन्यमेके सोक्तमात्मनस्तवं मन्यन्ते यर्षः सोऽहमिति ध्यातव्यम् य एतेन सौर्येण सोक्तेन श्रीसूर्यमहरहरुपतिष्ठन्ते धनधान्यबहुरत्न निर्व्याधिवन्त आयुष्यवन्त आरोग्यवन्तोन्नाद्यवन्तो रयिवन्तो धनवन्तो बलवन्तो बहुपुत्रवन्तः श्रीकामः शान्तिकामः पुष्टिकामस्तुष्टिकामो मेधाकामः प्रज्ञाकामः प्रजननकामः आयुष्यकाम आरोग्यकामोन्नाद्यकामः एवं भास्करस्याराधनं कुर्यात् गृहीमामक्षयार्थी व्याधिनाशनार्थी शत्रुनाशनार्थी धनार्थी मोक्षार्थी पुत्रार्थी जीवितार्थे चिन्तितार्थी ऐश्वर्यार्थी च कुर्वेद श्रीसूर्यनारायणस्यैव सायुज्यम् सरोपतां सलोकतामश्नुते पुत्री पशुमान् भवति सर्वमायुरेति नमः शौनकाय नमः शौनकाय नमः शौनकाय नमः परमर्षिभ्यो नमः परमर्षिभ्यो नमः परमर्षिभ्यः शान्ता पृथिवी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नोऽस्तु शिवादिशः प्रदिश बुद्धिशो नामो विश्वनः परिबान्धु सर्वतः शान्तिः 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 नमो ब्रह्मणे नमो अस्मग्नये नमः पृथिव्यै नमः ओषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे महते करोमि ॐ शान्तिः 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः सुष्ठुवागुंसस्तनूभिः यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः सारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः सुष्ठुवागुंसस्तनूभिः यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पापमापामभः सर्वाः अस्मादस्मादिनो मुदः अग्निर्वायुश्च सूर्यश्च सन्न्यस्करद्धिया वायमश्वारश्मिपदयः ेत्यात्मानो अद्रोहः देवीर्भुवनसोपरि पुत्रवत्वाय मे सुता महानाम्नीर्महामानाः सोमः सस्वः देवीः पर्यन्यसोपरि पुत्रवत्वाय मे सुता अपाश्न्युष्णिमपारक्षः अपाश्नुष्णिमपारखम् अपाघ्रामपचावर्तिम् अपदेवेरितो हिना वज्रं देवीरजीनागश्च देवसोपरि आदित्यानदितिं देवी योनिनार्थमुदेशना शिवानश्चन्दमा भवन्तु दिव्याः ओषधयः स्वर्णिका सरस्वती देव्योमसन्दृशी
स्मृतिः प्रत्यक्षमैर्ह्यम् अनुमानश्चतुष्टयम् येनैरादित्यमण्डलम् सर्वैरेव विधास्यते सूर्यो मरीचिमाधत्ते सर्वस्मात् भवनादधि तस्याः पाकविशेषेण सर्वङ्गालविशेषणम् न देव प्रभवात् काचित् क्षय्याच्छ्यन्दते यथा अन्नद्योऽभिसमायन्ति सोरस्तनेन निवर्तते एवं नानासमुत्थानाः संवत्सरग्रश्रिता अनुधश्च महसश्च सर्वे समवयन्द्रितम् सदैः सर्वैः समाविष्टः पुरस्सन्न निवर्तते अधिसंवत्सरं विद्यात् तदेव लक्षणे अनुभिश्च महद्भिश्च समारोढः प्रदृश्यते संवत्सरः प्रत्यक्षेण आधिसत्त्वः प्रदृश्यते अपरो विक्लिढः पिङ्गः एतद्वरुणलक्षणम् यत्रैतदुपदृश्यते सहस्रम् तत्र नीयते एकगो हिशिरो नानामुखे सहस्रम् उभयदः सप्तेन्द्रियाणि कल्पिनन्नेव निह्यते शुक्लकृष्णे संवत्सरस्य दक्षिणवामयोः पार्श्वयोः तस्यैषा भवति शुक्रन्ते अन्यद्य जतन्ते अन्यत् विषरोपे अहनीद्यौरिवासी विश्वाहिमाया अवशस्वधावः भद्रादे पोषन्निहरातिरस्विति नात्र भुवनम् न पूषा राघवः नादित्यः संवत्सर एव प्रत्यक्षेम प्रियतमं विद्यात् एतद्वै संवत्सरस्य प्रियतमगो रूपम् योऽस्य महानर्थमुत्पत्स्यमानो भवति इदम् पुण्यम् गुरुष्वेति समाहरणं दद्यात्